नमः सर्वेभ्यः। लघुसिद्धान्तकौमुद्याः अस्मिन् वर्गे सर्वेषां स्वागतम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। अद्य लघुसिद्धान्तकौमुद्याः हल्सन्धिप्रकरणे अपरः भागः आगमसन्धिविषयकः आरभ्यते। अस्माकं प्रक्रमे सप्तमः अध्यायः। मया अस्य अध्यायस्य करपत्रम् एतावता न प्रेषितं, पूर्णतः न सज्जीकृतं वस्तुतः, अतः सिद्धं कृत्वा प्रेषयिष्यामि। इतोपि 2-3 दिनेषु प्रेषयिष्यामि। गतेषु अध्यायेषु अस्माभिः आदौ संज्ञाप्रकरणं दृष्टं। संज्ञाप्रकरणे व्याकरणशास्त्रस्य ग्रन्थानां विषये, तेषाम् अध्ययनप्रकाराणां विषये ज्ञातवन्तः। ततः माहेश्वरसूत्राणि दृष्टानि। तत्र ये इत्संज्ञकाः वर्णाः, तेषाम् आधारेण प्रत्याहारनिर्माणम् अधीतं। प्रत्याहाराः प्रायेण प्रत्येकं सूत्रे उपयुज्यन्ते, अतः तेषाम् उपयोगः एतावता ज्ञात एव। ततः परमस्माभिः वर्णानां विषये विस्तरेण दृष्टं। के अज्वर्णाः, तेषां प्रभेदाः के, एवं हल्वर्णाः, तेषां प्रभेदाः। तत्र सर्वेषां वर्णानाम् उच्चारणस्थानम्, अभ्यन्तरप्रयत्नाः, बाह्यप्रयत्नाः, एवं स्थानप्रयत्नयोः आधारेण सवर्णसंज्ञा, सवर्णग्रहणम् इत्येवं सर्वे अंशाः वर्णानां विषये ज्ञाताः। ततः संहिता, संयोगः, पदम् इत्येताः तिस्रः संज्ञाः अपि अस्माभिः संज्ञाप्रकरणे दृष्टाः। ततः परम् अच्सन्धिप्रकरणे 7 अच्सन्धयः, यण् अयादि गुणवृद्धि पररूप सवर्णदीर्घ पूर्वरूपसन्धयः सर्वेपि अस्माभिः दृष्टाः। तत्र सन्दर्भे अथवा निमित्ते सत्यपि अच्सन्धिः अजादेशः कदाचित् न भवति। वर्णाः प्रकृतिरूपेण तिष्ठन्ति। तत्र प्रकृतिभावस्य नियमाः प्रकृतिभावनिमित्तं भवन्ति। प्लुतसंज्ञा, प्रगृह्यसंज्ञा च तत्सम्बद्धानि सूत्राणि अपि अस्माभिः अच्सन्धिप्रकरणे दृष्टानि। ततः हल्सन्धिप्रकरणम् आरब्धं गते अध्याये। तत्र जष्ट्वचर्त्वे झलाञ्जशोन्ते इति पदान्ते झलां जष्ट्व सन्धिः। चर्त्वं खरि च इत्यनेन खरिपरे झलां चर्त्वं भवति इति ज्ञातं। श्चुत्वं ष्टुत्वं स्तोश्चुनाश्चुः इत्यनेन सकारतवर्गयोः शकारचवर्गाभ्यां योगे श्चुत्वं भवति। षकारटवर्गाभ्यां योगे तयोरेव सकारतवर्गयोः ष्टुत्वं भवति इति ज्ञातवन्तः। नपदान्ताट्टोरणां तोषि शात् इति श्चुत्व-ष्टुत्वयोः निषेधसूत्राणि अपि अस्माभिः दृष्टानि। अनुनासिकसन्धिः यरोनुनासिकेनुनासिको वा इत्यनेन सूत्रेण विकल्पेन विधीयते। पुनश्च प्रत्यये भाषायां नित्यम् इत्यनेन वार्तिकेन अनुनासिकादौ प्रत्यये परे नित्यम् अनुनासिकसन्धिः भवति इत्यपि ज्ञातवन्तः। अनुस्वारसन्धिः मोनुस्वारः नश्चापदान्तस्य झलि इति सूत्रद्वयम् अनुस्वारं विदधाति। पूर्वसवर्णः परसवर्णः इति सन्धिद्वयमपि दृष्टम्। उदस्थास्तम्भोः पूर्वस्य झयोहोन्यतरस्याम् इति सूत्रद्वयेन पूर्वसवर्णः विधीयते। आदौ सकारस्य पूर्वसवर्णः थकारः भवति। उत्थानम्, उत्तम्भनम्, उत्तम्भनम् इत्यादिषु। हकारस्य वर्गचतुर्थः
पूर्वसवर्णः भवति। वाग्घरिः, तद्धितम्, अभ्रदः इत्यादिषु। परसवर्णसन्धौ अनुस्वारस्य परसवर्णः ययि परे अपदान्ते नित्यं भवति, पदान्तस्य विकल्पेन भवति। तवर्गस्य लकारे परे तोर्लि इत्यनेन परसवर्णः भवति। इत्येवं त्रीणि परसवर्णसन्धिविधायकानि सूत्राणि दृष्टानि। छत्वसन्धिः षष्ठोटी इति सूत्रेण शकारस्य स्थाने छकारः आदेशः विकल्पेन भवति। अटि परे इति सूत्रे उच्यते। वार्तिककारेण तु छत्वम् अमीति वाच्यम् इत्यनेन अमि परे झयः परस्य शस्य छः वा स्यात् अमि परे इति निमित्तं परिवर्तितं दृष्टम्। ततः अनुस्वारस्य अपवादत्वेन मकारस्य आदेशाः। मोराजि समःक्वौ इत्यनेन क्विबन्ते राजतौ परे मस्य मः दृष्टः। हेमपरे वा नपरेनः यवलपरे यवलावेति वक्तव्यम् इति शास्त्रैः। हकारस्य संयोगे मकार नकारैः एवं यवलैः संयोगे तत्र स एव वर्णः आदेशः विकल्पेन भवति इत्यपि दृष्टवन्तः। एवञ्च अस्माभिः हल् सन्धिषु प्रायेण सर्वे आदेशाः ज्ञाताः। अस्मिन् अध्याये वयं प्रायेण आगमान् पश्यामः। अत्र सर्वमपि आगमः इति नास्ति, कदाचित् अग्रे पश्यामः आगमस्य आदेशस्य मिश्रणम् अपि भवति। प्राधान्येन आगमाः अत्र दृश्यन्ते इत्यतः आगमसन्धयः इति अध्यायस्य नाम दीयते। तत्र 6 खण्डाः भविष्यन्ति अस्मिन् अध्याये। आदौ आगमस्थाननिर्णयः। यथा अस्माभिः आदेशानां स्थानं निर्णीतम्, अन्त्यस्य भवति वा सर्वस्य भवति वा इत्यादि। एवम् आगमाः कुत्र भवन्ति इति आदौ सामान्यज्ञानं प्राप्तव्यमस्ति। ततः कुक् तुक् इति आगमद्वयम्, एवं धुडागमः, ततः तुगागमः, ङमुडागमः। प्रायः एते आगमाः सर्वेपि नूतनाः एव स्युः, विरलाः अपि। ङमुडागमं विहाय कदाचित् तुगागमं विहाय अन्ये अत्र विधीयमानाः आगमाः पूर्वम् अज्ञाताः स्युः। इदानीं ससूत्रं तेषां ज्ञानं प्राप्तुं प्रयत्नं कुर्मः। ततः ऋत्वं तत्सम्बद्धानि कार्याणि इति सन्ति। वस्तुतः सत्त्वसन्धिः इति कश्चित् सन्धिः अस्ति। सः एकेन सूत्रेण विधीयमानः सन्धिः न। तत्र बहूनि परिवर्तनानि भवन्ति। तद् आहत्य सत्त्वसन्धिः इति नाम्ना व्यवह्रियते। तदेव अत्र ऋत्वं तत्सम्बद्धानि कार्याणि इत्यनेन सर्वत्र सत्त्वसन्धिः भवति। पुनश्च अन्ते अपरः तुगागमः। इत्येवं एतेषां विषये वयम् अस्मिन् अध्याये ज्ञातुं प्रयत्नं कुर्मः। अत्र मौखिकाभ्यासार्थं अष्टमाध्यायस्य तृतीयपादस्य आदौ कानिचन सूत्राणि चितानि सन्ति। अत्र आदौ कानिचन सूत्राणि तत्र सत्त्वसन्धिः इति यदुक्तं ऋत्वम् इति वस्तुतः तत्सम्बद्धानि सन्ति। ततः परं तत्र विसर्गः, विसर्गस्य आदेशाः इत्येवं बहूनि सूत्राणि सन्ति। पूर्वम् अधीतानि तत्र अनुस्वारः तत्सम्बद्धानि सूत्राणि अपि अत्रैव अन्तर्भवन्ति। अतः आहत्य अस्य अध्यायस्य अग्रिम अध्यायस्य उभयोः अध्याययोः मिलित्वा अयमेव मौखिकाभ्यासः भविष्यति। अष्टमाध्यायस्य तृतीयपादे प्रथमसूत्रादारभ्य 41 सूत्रपर्यन्तम् इदानीम् अध्यायद्वये वयं पठामः।
So one more announcement here. Yes, here there is a error in numbers 7374 etc. I will correct them. So with regard to Maukhika Abhyasa, initially we tried to memorize the Maheshwara Sutras and then the Sthana, Yatna, etc. Then we have tried to memorize a section of the Shashtadhyaya. So from Iko Enachi till Hashicha. Then we have memorized 8-4 from Stoshchunashchuhu till A. And then this is the section 831 Matuvasoru Sambuddhau Chandasi till the 41st Sutra. Okay. So I will teach these sutras for maybe 2 or 3 classes. After that, there will be opportunity for you to chant this Maukhika Abhyasa during the class. Prativargam Vargasya Adau Dashanimeshaha. So 1 or 2 persons, not today. So maybe 2 or 3 classes I will teach this portion. But meanwhile, please revise all the oral practice portions that we have been learning since the beginning of the course. So after maybe next week or after that, in each class, 1 or 2 persons, you can recite the complete Maukhika Abhyasa starting from Ayund till wherever you have done, preferably till the end. Okay, whatever we have done. So whoever wants to chant can drop me an email and I will give you a chance during class. So please try. It will be very good if you can memorize. Kantapatham kritva vadanti chet bahu uttamam. Or else you can have a copy in your hand and you can read. Okay, so please practice well and make sure you cover the entire thing. I repeat, this oral practice is very, very, very beneficial in the future. As and when we learn more and more sutras, knowing the Ashtadhyayi. So the ideal is, of course, memorizing the entire Ashtadhyayi. Purvatana kale adau sampurnam Ashtadhyayim pathayitva tadanantarameva arthakathanam iti sampradayah asit. Balye eva अष्टाध्याय्याः कण्ठपाठः इति परम्परा एव आसीत्. अधुना तु अस्माभिः तन्न क्रियते. अत्यन्तं लघुभागः एव स्वीकृतः, किन्तु अयं भागः अत्र ये पठन्ति तैः कण्ठस्थीकरणीयः इति मम इच्छा. अतः कृपया अभ्यासं कुर्वन्तु. अहं पुनः वक्ष्यामि. ततः परं प्रतिवर्गम् एकस्य वा द्वयोः वा अवकाशः भविष्यति. अत्र वक्तुम् अर्हन्ति. Okay, but before you volunteer to chant here, you should have learnt it well. I will evaluate whoever is chanting and give a feedback. Arambham kurmah. Ekam kshanam. Rama Bhagini, anuvadati va? Matuvaso rusambuddhau chandasi. Matuvaso rusambuddhau chandasi. Matuvaso rusambuddhau chandasi. Atranunasikah purvasya tuva. Atranunasikah purvasya tuva. Atranunasikah purvasya tuva. Atoti nityam. Atoti nityam. Atoti nityam. Anunasikat paronuswaraha. Anunasikat paronuswaraha. Anunasikat paronuswaraha. Samassuti. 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 Pumahkhayyam pare. Pumahkhayyam pare. Pumahkhayyam pare. Naschavya prashan. Naschavya prashan. Naschavya prashan. Ubhayatharkshu. Ubhayathakshu. Ubhayathakshu. Dirghadati samana pade. Dirghadati samana pade. Dirghadati
समानपादे नृन्पे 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 स्वतवान् पायौ स्वतवान् पायौ स्वतवान् पायौ कानां रेडिते कानां रेडिते कानां रेडिते ढोढे लोपः ढोढे लोपः ढोढे लोपः रोरि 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 खरवसानयोर्विसर्जनीयः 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 रोस्सुपि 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 भो भगो अघो अपूर्वस्य योषि भो भगो अघो अपूर्वस्य योषि भो भगो अघो अपूर्वस्य योषि व्योर्लघुप्रयत्नतरः शाकटायनस्य व्योर्लघुप्रयत्नतरशाकटायनस्य व्योर्लघुप्रयत्नतरः शाकटायनस्य लोपशाकल्यस्य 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 ओतोगार्ग्यस्य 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 उञि च पदे ऊनि च पदे ऊनि च पदे हलि सर्वेषां हलि सर्वेषां हलि सर्वेषां मोनुस्वारः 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 नश्चापदान्तस्य झलि नश्चापदान्तस्य झलि नश्चापदान्तस्य झलि मोराजि समः क्वौ मोराजिः समः क्वौ मोराजिः समः क्वौ हेमपरे वा हेमपरे वा हेमपरे वा न परेणः न परेणः न परेणः ङ्णोः कुक्टुक्षरि ङ्नोः कुक्तुक्षरि ङ्नोः कुक्तुक्षरि डस्सि धुट् धस्सि धुट् धस्सि धुट् नश्च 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 शितुक् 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 ङमो ह्रस्वादचि ङमुन्नित्यम् नमो ह्रस्वादचि ङमुन्नित्यं नमो ह्रस्वादचि ङमुन्नित्यं मय उञो वो वा मय उन्यो भूवा मय उन्यो भूवा विसर्जनीयस्य सः विसर्जनीयस्य सः विसर्जनीयस्य सः शर्परे विसर्जनीयः शर्परे विसर्जनीयः शर्परे विसर्जनीयः वाशरि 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 कुप्वोः कः पौच कुप्वो खप्पौ च कुप्वो खप्पौ च सोपदादौ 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 इणः इनशः इणशः नमस्पुरसोर्गत्योः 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 इदुदुपधस्य चाप्रत्ययस्य ईदुदुपधस्य च प्रत्ययस्य ईदुदुपधस्य च प्रत्ययस्य धन्यवादाः। अद्य अस्य अध्यायस्य प्रथमखण्डे वयम् आगमानां सामान्यपरिचयं प्राप्नुमः। तथा आगमः कुत्र भवति इति ज्ञातुं परिभाषाद्वयम् अस्ति, तयोः विषये अपि जानीमः। आगमः नाम कः? पूर्वमेव अस्माभिः दृष्टं। शत्रुवदादेशः, मित्रवदागमः। आदेशः विद्यमानम् एकं वा बहून् वा वर्णान् सम्प्रेष्य तेषां स्थाने आदेशः भवति। आगमः तु विद्यमानानां वर्णानां मध्ये एव
नूतनस्य वर्णस्य वर्णसमुदायस्य वा व्युत्पत्तिः उत्पत्तिः आगमः इति कथ्यते. सो आगच्छति इति आगमः. पूर्वं विद्यमानाः सर्वेपि वर्णाः तथैव तिष्ठन्ति, नूतनस्य वर्णस्य उत्पत्तिः भवति इति आगमस्य तात्पर्यम्. उदाहरणानि कानिचन पश्यामः. यत्र अष्टाध्याय्याम् आगमाः निर्दिश्यन्ते. यथा आदेशाः तथा आगमानामपि प्रथमा विभक्त्या एव निर्देशः क्रियते. आगमः अपि विधेयः अथवा कार्यं भवति. अतः आगमानां निर्देशः अपि प्रथमा विभक्त्या एव भवति. सामान्य सूत्र किं विभक्तयः यथा षष्ठी विभक्तिः भवति, सप्तमी भवति, पञ्चमी भवति, एताः सर्वाः अपि भवन्ति. उदाहरणानि कानिचन पश्यामः. लुङ् लङ् लृङ्क्षु अट् उदात्तः इत्युच्यते. अत्र अट् इति आगमः. अट् इत्यत्र वस्तुतः आगमः अकारः. अस्माभिः अत्र धातोः आगमः क्रियते. धातोः अकारस्यैव योजनं क्रियते. अतः आगमवर्णः केवलम् अकारः. तत्र ट इति टकारः यः श्रूयते सः इत्संज्ञकः. हलन्त्यम् इत्यनेन उपदेशे अन्त्यं हल् इत् भवति. उपदेशः नामकः धातुसूत्रगणोणादि वाक्यलिङ्गानुशासनम् आगमप्रत्ययादेशाः. आगमः अपि उपदेशः. तत्र अन्ते विद्यमानस्य हल्वर्णस्य टकारस्य इत्संज्ञा भवति. तर्हि सः एषः अट् इति आगमः टित् आगमः इति उच्यते. टित् इत्युक्ते टकारः यत्र इत्संज्ञकः अस्ति सः टित्. तर्हि अनेन सूत्रेण किमुच्यते? धातोः अकारस्य योजनं क्रियते इत्येव उच्यते. तत्र टकारः इत्संज्ञक्त्वेन अस्ति. अतः अडागमः टित् आगमः इत्युच्यते. एवमेव आट् अजादीनाम् इत्युच्यते. तत्र आट् इति आगमः. अत्र कः वर्णः तर्हि योज्यते? आकारः. अत्र अकारस्य योजनं क्रियते. आट् इत्यत्र तु आकारस्य योजनं क्रियते. अतः आगमः आकारः, टकारः तत्र इत्संज्ञकः. अयम् अपि आगमः टित् आगमः भवति. अन्यमेकम् आगमं पश्यामः. ह्रस्वनद्यापो नुट् इत्युच्यते. अत्र एतेषां सूत्राणाम् अर्थविषये चिन्तनम् इदानीं मास्तु. Don't worry about what these sutras are telling. I am just pointing out the agamas. Try to observe the agamas and understand their features. Do not worry about what the sutra is. एतेषां सूत्राणां कः अर्थः इत्यादि अस्माभिः इदानीं नोच्यते. अस्तु. ह्रस्वनद्यापो नुट् इत्यस्ति. अत्र नकारः एव आगमः. वस्तुतः अस्माभिः अत्र कः वर्णः योज्यते? नकारः योज्यते. न द हलन्त नकार न इत्येव आगमः. तर्हि अत्र उ अस्ति, ट अस्ति. उकारः उच्चारणार्थः. तत्र नकारः टकारः अस्ति चेत् उच्चारणं कर्तुं न शक्यते. यथा हयवरट् इत्यादिषु अकारः उच्चारणार्थः, एवम् अत्र आगमे उकारः उच्चारणार्थः भवति. टकारः इत्संज्ञकः. अतः अयमपि आगमः टित् आगमः भवति. एतेषु त्रिषु अस्माभिः टित् आगमाः दृष्टाः. प्रथमे
अट् इत्यत्र केवलम् अकारस्य योजनं क्रियते, आट् इत्यत्र आकारस्य, नुट् इत्यत्र नकारस्य, अत्र उकारः उच्चारणार्थः। एते केचन आगमाः। इदानीम् अन्यान् कांश्चित् आगमान् पश्यामः। भियो हेतुभये शुक् इति सूत्रमस्ति, तत्र शुक् इति आगमः। अत्र षकारः आगमः। कस्य वर्णस्य योजनं क्रियते? षकारस्य। उकारः अत्रापि उच्चारणार्थः। ककारः इत्संज्ञकः। पूर्वत्र दृष्टेषु उदाहरणेषु तकारः इत्संज्ञकः आसीत्, अत्र तु ककारः इत्संज्ञकः अस्ति। अतः अयम् आगमः कित् आगमः इति उच्यते। सो पूर्वं तित् आगमः आसीत्, अयं कित् आगमः। एवमेव आने मुक् इत्यस्ति। मुक् इत्यत्र मकारः योज्यते, उकारः उच्चारणार्थः, ककारः इत्संज्ञकः। अयमपि कित् आगमः. So when I say agama here, what is the actual letter that you will be adding? In bhiyo hetu bhaye, we will just be adding the sh. We will see the examples later. In ane muk, we are just adding a m. The ukara there is simply to facilitate pronunciation. There is no other purpose for the ukara. You cannot pronounce two consonants together. So there is an ukara to ease pronunciation. The kakara is it and it has a very specific purpose. That is what we will see today. So whenever we see any agama, the first thing is to understand what is it to be added, what is the it samya letter. The ucharanartha you can ignore, it is just there for pronunciation. एवमेव सर्वत्र आगमः एकस्यैव वर्णस्य इति न चिन्तयन्तु। एतावता किं दृष्टम्? अकारः, आकारः, नकारः, षकारः, मकारः, अत्र सर्वत्रापि एकः एव वर्णः योज्यते, किन्तु सर्वत्र तथा नास्ति। आज्जसेः असुक् इति अस्ति। असुक् इत्यत्र अस् इति आगमः। अकार सकारयोः समुदायः आगमत्वेन विधीयते। सो अस् इति आगमः, उकारः उच्चारणार्थः, ककारः इत्संज्ञकः। अतः अयमपि कित् आगमः। पूर्वं दृष्टाः त्रयः टित् आगमाः, अत्र दृष्टाः त्रयः कित् आगमाः। अयम् आगमेषु द्वितीयः प्रकारः, यत्र ककारः इत्संज्ञकः भवति। तृतीयः अपि प्रकारः अस्ति आगमेषु, अम् सम्बुद्धौ इत्युच्यते। तत्र अम् इत्यत्र अकारः आगमः, मकारः अत्र इत्संज्ञकः। अतः अयं मित् आगमः। So a is to be added. At iti agame api akarasya yojanam kriyate. Am iti agame api akarasya yojanam kriyate. Kintu at iti tit agamaha, am iti mit agamaha. Arurdvishadajantasya mum iti sutramasti. Atra m u m. अत्र आगमवर्णः अपि मकारः, इत्संज्ञकः अपि मकारः, मध्ये उकारः उच्चारणार्थः अस्ति। अतः अयमपि मित् आगमः। इदितो नुम् धातोः। तत्र नुम् इत्यस्ति, नकारः आगमः, उकारः उच्चारणार्थः, मकारः इत्संज्ञकः। एवं च अयमपि मित् आगमः भवति। एवं च अस्माभिः किं ज्ञातम् एतावता? आगमस्य स्वरूपम् अष्टाध्याय्यां कथं भवति,
इति चेत् तत्र अंशत्रयं भवति। एकः आगमः इत्युक्ते यः वर्णः वस्तुतः योज्यते, that letter which you are actually adding. It can be either a single ach, or it can be a single hal, or it can be a combination of ach and hal. केवलः एकः अज्वर्णः आगमः भवितुमर्हति, केवलः हल् वर्णः आगमः भवितुमर्हति, अथवा अज्झलोः समुदायः. So multiple letters, some of them are hal and some of them are ach. So त्रयमपि सम्भवति. यत्र केवलः अज्वर्णः अस्ति तत्र उच्चारणार्थम् अन्यस्य कस्यापि वर्णस्य अपेक्षा नास्ति. इत्सम्यकत्वेन तु तकारः ककारः मकारो वा योज्यते. So any of these three. So we have it, etc. At, आट सर्वेपि आगमाः भवन्ति. यत्र केवलः हल् वर्णः अस्ति तत्र उच्चारणार्थम् उकारः योज्यते, इत्सम्यकः वर्णः भवति. धुट् इत्युक्ते धकारागमः, मुक् इत्युक्ते मकारागमः, नुम् इत्युक्ते नकारागमः, एवम् आगमः भवति. यत्र तु समुदायः अस्ति तत्रापि उकारः उच्चारणार्थं भवति. एतेषु त्रिषु एकः कश्चित् इत्सम्यकः भवति. असुक् इत्यत्र अस् इति आगमः, आनुक् इत्यत्र आन् इति आगमः. एवमेव सामान्यतः आगमस्य स्वरूपं भवति. अत्र तारेकम् अस्ति. सामान्यतः 99% उकारः एव आगमेषु उच्चारणार्थं प्रयुक्तः अस्ति पाणिनिना. प्रायः एकत्र वा द्वित्र वा अकारः उच्चारणार्थः अस्ति. रम् इति कश्चित् आगमः अस्ति. वेरी वेरी रेर्. So mostly the उच्चारणार्थ वर्ण is ukara. This is just a general idea of the agamas. Agamas can be any of these kinds. So we should learn to identify what exactly is the letter to be added. We should also identify what is the itsamyaka varna. Tarhi agamah trividhah bhavati. Tit, kit, mit. So tit ityukte yatra takaraha itsamyakaha. कित् इत्युक्ते यत्र ककारः इत्सम्यकः, मित् इत्युक्ते यत्र मकारः इत्सम्यकः. किमर्थम् एते इत्सम्यकवर्णाः इति चेत् एषः आगमः कुत्र भवेत्? पूर्वं योजनीयः वा, मध्ये योजनीयः वा, अन्ते योजनीयः वा? Say whenever you are taking say a dhatu, so a dhatu like say for example bhu. Okay, so bhu ityatra varnadvayam asti, bhakarah asti, ukarah asti. Idanim maya uchyate adagamah bhavati. Adagamah ityukte kim? Akarah kutrachid yojaniyah. Tarhi kutra yojaniyah iti prashnah bhavati. Adau bhakarat purvam akarah yojaniyah va, ऊकाराद् अनन्तरम् अन्ते अकारः योजनीयः वा, अथवा भकार ऊकारयोः मध्ये अकारः योजनीयः वा इति प्रश्नः भवति. Where should I actually place the agama? Should I put it before the sthani? Sthani tu atrapi bhavati. षष्ठी स्थाने योगा इत्यतः षष्ठी विभक्तौ स्थानिनः निर्देशः क्रियते. अतः धातोः अडागमः इत्युच्यते. किन्तु धातौ यत्र बहवः वर्णाः भवन्ति, धातोः पूर्वं योजनीयं वा, परं योजनीयं वा, मध्ये योजनीयं वा इति सन्देहः उत्पद्यते. तदर्थं पाणिनिना एवं त्रयः अनुबन्धाः इत्सम्यकवर्णाः उपयुज्यन्ते. तेषाम् आधारेण कुत्र आगमः भवति इति ज्ञातुं शक्यते. तदर्थं परिभाषाद्वयं
प्रणीतमस्ति अष्टाध्याय्याम् आद्यन्तौ टकितौ मिदचोन्त्यात् परः इति। तत्र प्रथमाध्याये प्रथमपादे एव इदं सूत्रद्वयमस्ति। लघुकौमुद्याम् अधुना एका एव परिभाषा उच्यते, अग्रे कदाचित् मित् आगमानां विषये उच्यते, किन्तु ज्ञानार्थं वयं परिभाषाद्वयमपि अधुनैव पठामः, तेषां कः अर्थः इति जानीमः। तत्र प्रथमं सूत्रमस्ति आद्यन्तौ टकितौ इति। पदद्वयमेव अस्ति। आदि अन्तौ प्रथमा विभक्तौ द्विवचनं, टकितौ इत्यपि प्रथमा द्विवचनम्। अत्यन्तं सरलमेव स्यात्। सो टकितौ इत्युक्ते टित् तथा कित्। सो टित् कितौ यस्य उक्तौ तस्य क्रमात् आदि अन्तावयवौ स्तः। तत्र आद्यन्तौ इत्युक्ते आदिश्च अन्तश्च आद्यन्तौ, टश्च कश्च टकौ। सो टकारः ककारः, टकौ इतौ ययोः तौ टकितौ। सो टकितौ is a combination of tit and kit. So tit kitau आद्यन्तौ. So क्रमशः टित् आगमः आद्यवयवः भवति, कित् आगमः अन्तावयवः भवति. So very simple. A tit agama is added to the beginning, a kit agama is added to the end. टित् आगमः टित् अस्ति चेत्, यथा अट् इत्यत्र टकारः इत्संज्ञकः अस्ति चेत् आदौ योजनीयं भवति। यदि ककारः इत्संज्ञकः अस्ति तर्हि अन्ते योजनीयः भवति इत्येव सूत्रस्य अर्थः। इट्स् वेरी सिम्पल्। उदाहरणं पश्यामः। ईड् इति धातुः अस्ति। ईडस्तुतौ इति। गणाधीशमीशानसूनुं तं ईडे वन्दे इत्यर्थः। तत्र किमुच्यते, तत्र द्वे इति यः प्रत्ययः, सो फर्गेट् वाट् इस् सार्वधातुक, द्वे इति कश्चित् प्रत्ययः, तस्य इट् इति आगमः उच्यते। यदा कुत्रापि आगमः अस्ति तत्र स्थानी कः, आगमः कः इति ज्ञातव्यम्। अत्र इट् इति आगमः। इट् इति चेत् इकारः आगमः, टकारः इत्संज्ञकः। कस्य भवति इडागमः? द्वे इति प्रत्ययस्य भवति। ईड् धातुः अस्ति, द्वे इति प्रत्ययः अस्ति। इदानीं किमुक्तं? द्वे इति प्रत्ययस्य इडागमः इत्युच्यते। डोंट गेट कंफ्यूज्ड बिटवीन ईड एंड इट। ईड इति धातुः, इट् इति आगमः। इदानीं कुत्र भवेत्? यदि वयम् इकारं पूर्वं योजयामः तर्हि इद्वे इति भवति। यदि अनन्तरं योजयामः तर्हि द्वे इति भवति। सूत्रेण किम् उक्तम्? आद्यन्तौ टकितौ, टित् आगमः आदौ भवति इति उक्तम्। अतः द्वे इत्यस्य पूर्वं, at the beginning of द्वे we have to add the e. So ईड् इद्वे, ईडिद्वे इति रूपं भवति। ईड् धातोः मध्यमपुरुषे बहुवचने ईडिद्वे। तत्र ईड् धातुः द्वे प्रत्ययः, द्वे प्रत्ययस्य इट् इति आगमः भवति, सः आदौ भवति। किमर्थम् आदौ भवति? सः टित् आगमः अस्ति। टित्वात् आद्यवयवः अयम् आगमः। So any tit agama is to be added to the beginning of the sthani. Sthani asti द्वे। तत्र सूत्रमत्र न दत्तम्। ईडजनोर्द्वे च इति सूत्रमस्ति। तत्र द्वे is the sthani and ikara is added to the beginning of द्वे. अतः इद्वे इति भवति। इदानीं प्रत्ययः भवति इद्वे इति। आगमसहितं रूपम् इदम्। अग्रे गच्छामः। अन्यत् किमुक्तं? कित् आगमः चेत् अन्ते भवति।
भी धातोः निच् प्रत्यये परे शुक् इति आगमः भवति। भियो हेतुभये शुक् इति सूत्रमस्ति। भी धातुः स्थानी तत्र शुक् इति आगमः। तत्र भी अस्ति, निच् अस्ति, निच् प्रत्ययः, तत्र इ इति प्रत्ययः भवति। इदानीम् अयं षकारागमः आदौ क्रियते चेत् ष भी इति भवति, अन्ते क्रियते चेत् भीषु इति भवति। तत्र कित् अस्ति, कित्वात् आदि अन्तौ ट कितौ, कित् आगमः अन्ते इति उक्तत्वात् भीषु इ इति भवति। सो भीषि, भीषयति इति रूपं भवति। टु फ्रैटन् somebody इत्यर्थे भीषि इति धातुः भवति। तत्र भी धातोः शुक् आगमः अन्ते भवति। अस्यैव धातोः यदि अट् इति आगमः करणीयः, यथा लङ् लकारे सर्वेषां धातूनाम् अट् इति आगमः क्रियते, तदा किं भवति, अभी इति भवति। भी धातोः आदौ अट् इति आगमः क्रियते टित्वात्, किन्तु धातोः अन्ते षकारः योज्यते। किमर्थं, सः आगमः कित् अस्ति। अतः आद्यन्तौ टकितौ उभयत्रापि स्थानी अस्ति धातुः भी इति, किन्तु आगमः टित् अस्ति चेत् आदौ भवति, कित् अस्ति चेत् अन्ते भवति। Now bhish is the form we get by adding a kit agama, which is shuk. एवं च आद्यन्तौ टकितौ इत्यनेन टित् आगमः आदौ भवति, कित् आगमः अन्ते भवति इति उक्तम्। तृतीयः आगमः अस्ति मित् आगमः। तदर्थं सूत्रमस्ति मिदचोन्त्यात् परः इति। मित् अचः अन्त्यात् परः इति छेदः। अचः अन्त्यात् परः भवति। मित् इत्येषः आगमः अचः अन्त्यात् परः भवति। कः अर्थः, अचां मध्ये यः अन्त्यः तस्मात् परः तस्यैव अन्तावयवः मित् स्यात् इति सूत्रार्थः। इत्युक्ते अचां मध्ये स्थानी भवति, स्थानिनि बहवः अज्वर्णाः भवेयुः। तत्र यः अन्तिमः अज्वर्णः तस्मात् अनन्तरं मित् आगमः भवति। If you remember, there was a similar samnya. It's totally unrelated. We saw the T, right? Acho antyadi T. So starting from the last ach, whatever comes is called T. Here again, amongst all the ach varnas, after the last ach, so a mit agama is placed immediately next to the final ach of the sthani. Sthaninah antima ajvarnadhanantaram mit agamah bhavati. उदाहरणं पश्यामः। अनडुः इति शब्दः अस्ति। अनडुः इत्युक्ते वृषभः इत्यर्थः, a bull or an ox. तत्र संबुद्धि प्रत्यये परे, संबुद्धिः इत्युक्ते संबोधन प्रथमा विभक्तौ अम् इति आगमः उच्यते। सो अम् इत्युक्ते अकारः आगमः, अयं मित् आगमः अस्ति। सो अनडुः सु इत्यस्ति। इदानीम् अनडुः इति शब्दे अ न अ ड उ ह एतावन्तः वर्णाः सन्ति। कति अज्वर्णाः सन्ति? त्रयः अज्वर्णाः सन्ति। आदौ अकारः, मध्ये अकारः, अन्ते उकारः। एते त्रयः अचः। अचां मध्ये यः अन्त्यः, अन्तिमः अज्वर्णः उकारः। सो तस्मात् परः,
So ukarat anantaram akaragamah bhavati. So u a. So anadu a h agre hakarah tathaiva bhavati. So anadu a antyad achah parah avayavah mit bhavati. So we get anadu a u plus a va इको एणचि इत्यनेन अचि परे उकारस्य वकारादेशः भवति अनड्वः इति भवति हे अनड्वन् इति रूपम् तत्र विशिष्टः शब्दः किन्तु अत्र अनडुः इत्यत्र अमागमः करणीयः चेत् कुत्र भवति अन्त्याद् अचः उकारात् परः अकारागमः भवति सो अचां मध्ये यः अन्त्यः तस्मात् परः मित् आगमः भवति रात्रि शब्दस्य मुम् आगमः उच्यते तत्र रात्रि चर कृदन्त शब्दः तत्र रात्रि शब्दस्य मुम् इत्युक्ते मकारागमः उच्यते अत्र पश्यामः चेत् ऋ आ त् ऋ इ इत्यस्ति सो अच् द्वयमस्ति वस्तुतः अचौ द्वौ अज्वर्णौ स्तः तयोः अन्त्यः इकारः इकाराद् अनन्तरं मकारः भवति रात्रिं चर अग्रे अनुस्वारः परसवर्णः रात्रिञ्चरः राक्षसः इत्यर्थः भवति यदि शब्दः अजन्तः अस्ति तर्हि अन्ते एव भवति सो रिमेम्बर् मित्तागम if the sthani is ajanta it will appear like you are adding it to the end if the shabda is halanta then it will not be added to the end instead it will be added before the final ach अतः मिदचोन्त्यात् परः अन्त्यादचः परः मित्तागमः भवति एवम् आगमः त्रिविधः टित् कित् मित् टित् आगमः आदौ भवति कित् आगमः अन्ते भवति मित् आगमः अन्त्यादचः परः भवति इत्येतावदेव तत्र परिभाषासूत्रद्वयमस्ति आद्यन्तौ टकितौ मिदचोन्त्यात् परः प्रश्नाः सन्ति ततः पूर्वम् अभ्यासः प्लीज ट्राई टू डू ओनली व्हाट इज आस्क्ड अत्र 10 वाक्यानि सन्ति अत्र सूत्रं मया न दत्तं यतोहि सूत्रस्य अर्थः ज्ञातुं क्लेशः भवति पठ धातोः लङ्लकारे परे अट् आगमः इत्यस्ति किं करणीयं कः वर्णः आगमः which is the agama अट् इत्युक्ते अकारः आगमः कस्य स्थाने भवति षष्ठी विभक्तौ अस्ति पठ सो पठ धातोः अट् अकारः इत्युक्ते किं भवति सो पठ इति धातुः अस्ति अत्र अ इति योजनीयं कुत्र योजनीयं टित् आगमः अस्ति अतः आदौ योजनीयम् आद्यन्तौ टकितौ इत्यनेन अपठ इति भवति एतावदेव लेखनीयम् you have to result what you get after you add the agama आगमे कृते किं रूपं भवति इति वक्तव्यं कुत्र भवति आगमः अकारागमः आदौ भवति अपठ इति भवति एवमेव सर्वेषु वाक्येषु दृष्ट्वा निर्णयः करणीयः इति गृहकार्यम् इदानीं 5 निमेषाः सन्ति प्रश्नानाम् उत्तरं दातुं प्रयते Will we get today's slides or notes? Yes, of course. I will upload today's presentation by tomorrow with the exercise. So you can use that. Complete handout I will try to send before the next class.
Okay. How to make out where Adi and where Antya? Of course. Tatra yatha sankhya manudesha samanam. Adi antau ta kitau. So it is yatha sankhya. So Adi is tit and Antya is kit. So respectively ityartha. Yatha sankhya manudesha samanam. Can we call anything as sthani? षष्ठी निर्दिष्टः स्थानी वयं सूत्राणि पश्यामः चेत् तत्र षष्ठी निर्देशः भवति यथा भियः हेतुभये शुक् इति अस्ति तत्र भियः इति षष्ठी विभक्तिः तत्र लुङ् लङ् ऋङ्षु इत्यत्र धातोः इति अनुवर्तते धातोः इति षष्ठी सो स्थानषष्ठी भवति सूत्रेषु तस्य स एव स्थानी भवति हलन्तः आगमः चेदस्ति अजन्तः आगमः चेत् नास्ति प्रश्नः नावगतः मया तत्र कदाचित् भ्रमः भवति किल इति प्रश्नः अट् इत्युक्ते अट् प्रत्याहारः वा अट् आगमः वा इति व्याख्यानं दृष्ट्वा तत्र प्रसङ्गं दृष्ट्वा there are two ways one is the context so if he is giving a series of agamas it has to be an agama also the pratyaharas when you say at as a pratyahara is not vidheya in this particular context it is in prathama vibhakti so there are several ways vayam sutram if we see the previous and next contexts if we look at the commentaries it is very clear whether at is a pratyahara or is an agama. Is tit different from ti samya? Yes, of course, we've seen that. I think that was asked earlier. Two people have asked, U instead of ucharanartha, can anunasika ukara have been used? Is there a difference? There is a subtle difference. If the ukara is anunasika and gets it samya, then also it is deleted. But the thing is, whenever there is an it samya, we try to ask what is the prayojana of the it samya. All the labels used by Panini have a specific purpose. Okay. Therefore, even in dhatus we see if akara is it or if ikara is it or ukara is it, there are different prayojanas. So there is no such purpose here and therefore we say ucharanartha. But there are some Vaiyakaranas who say even ucharana is a prayojana and therefore here also you can say it is an anunasika ukara and you can delete it. It is fine, it doesn't make any difference. You can say atra num ityatra nut ityatra va ukaraha anunasikaha ataha upadeshaya janunasika iti samya bhavati lopaha bhavati. Kim prayojanam iti ched ucharanam eva prayojanam ityeva jnatavyam. The only thing you have to understand whether you say ucharanarthaha ukaraha or you say anunasikaha ukaraha itsamyakaha. Tasya kim prayojanam yatra kutrapi itsamya asti ched tasya prayojanam bhavati. Yatha atra tit asti ched adau yojanam prayojanam. Kit asti ched ante yojanam prayojanam. एवमेव तस्य अनुनासिकस्य उकारस्य किं प्रयोजनम् इति चेत् तत्र उच्चारणमेव प्रयोजनम् अन्यत् किमपि प्रयोजनं नास्ति इति वक्तव्यम् कैश्चित् वैयाकरणैः तथैव मन्यते उच्चारणार्थाः वर्णाः अपि अनुनासिकाः इत्संज्ञा भवति इति इट् डजन्ट् मेक् एनी डिफरेन्स् प्राक्टिकली अन्यः प्रश्नः अकारो वा आकारो वा उच्चारणार्थम् उपयोक्तुं शक्यते इति सत्यमेव उच्चारणार्थं यः कोऽपि वर्णः उपयोक्तुं शक्यते but he has maintained a pattern which makes it very easy to identify the agamas. So in most of the agamas, the moment you see nut or num or mum, you will be able to instinctively say that it is an agama. Whereas akara as ucharana is used everywhere, even for adeshas, bahutra akaraha ucharanartham upayujyate eva. अतः अत्र विशिष्य पाणिनिना उकारः स्वीकृतः अस्ति. Of course it could have been any
letters. So to identify agama, remove the takara, kakara, makara and the ucharana varna. The remaining letter or letters is agama. Yes, in 95% of the cases, that is the case. That is correct, basically correct. Okay. So there may be a few very, very rare exceptions, but that is correct. Okay. In the homework, we don't know which is the sthani. Whatever is Shashti is the sthani. अष्टाध्याय्याम् अत्र वाक्ये अपि षष्ठी विभक्तौ यत् निर्दिश्यते स एव स्थानी. So maya sutram na dattam, but whatever is in Shashti is the sthani, even for the homework. What all sutras to be memorized? For what? I didn't understand. If you are asking about the Maukhika Abhyasa, whatever we have been doing so far, this chapter and next chapter, it is 831 to 8341, along with the earlier chapters. Agamaha pratipadikam pratyayah ubhayoh bhavati va. Agama can be added to anything. It can be added to a dhatu, it can be added to a pratyaya, to a pratipadika. Anything can get an agama. The only indicator is the sthani. What is the sthani? Sthani can be pratyaya, can be dhatu, can be shabda, anything. So again, in case of certain kridantas, when idagama happens, how does ikara attach at the end of the dhatu instead of the front? It is the key point. Idagama is not for the dhatu. Idagama is for the pratyaya. Always idagama is for the pratyaya only. So that is why we are adding it to the beginning of the pratyaya. Say pathas tum. E is added to the beginning of the tum pratyaya. So it becomes path itum. Path itva. Pathitva. So we don't understand it, but when we see the sutras, tatra pratyayasyaiva idagamaha vihitaha natu dhatoho. Pratyayasya adau idagamaha bhavati. Okay. So there is one more question. I want to answer that, a very important question before going into the project. I have some things to tell about the project. So it will take maybe 10 more minutes. If you have other commitments, you are free to leave. Okay. So the first thing, a very, very important point, which I still don't understand why many people still have a doubt. Samhita nitya vaikalpiki iti asti. Evam sandhihi nityam vikalpaha ityasti. Tatra kaha bhedaha iti bahubhihi prithyate. So saeva prashnaha bhinnaihi bhinnaritya prithyate. Yada samhita udaharanartham parasavarnaha vikalpaha ityuchyate. Right? So samhita athava anuswaraha. Kimapi samhita nasti chet sandhihi na bhavati tarhi sandhihi kimartham vikalpena diyate iti prashnaha. So samhita being vikalpa and sandhi being vikalpa are different. Sandhihi vikalpaha ityukte samhitayam satyam api sandhihi vikalpaha ityeva arthaha. Udaharanartham vayam samasta padam kinchit स्वीकुर्मः चेत् यथा षण्मुखः इत्येव अस्ति. Sorry. So षड् मुखः, षट् मुखानि यस्य इति समासः. समासे संहिता नित्या भवति. किन्तु संहितायाः नित्यत्वे अपि रूपद्वयमपि साधु. So अत्र रूपद्वयमपि शुद्धम् इति बोधयितुं सन्धेः विकल्पः दीयते. So samhita being optional and sandhi being optional are not the same. So yada asmabhihi sandhihi nityah va sandhihi vikalpena va iti चिन्तनं क्रियते तदा कः आशयः इति चेत्
संहिता अस्ति चेदपि सन्धेः विकल्पः कदाचित् सम्भवति अतः रूपद्वयमपि साधु इति बोधयितुं सन्धेः विकल्पः दीयते इदानीम् अन्यः तत्र प्रश्नः अस्ति पदान्ते परसवर्णः अस्ति पदान्ते परसवर्णः चेत् तत्र किमर्थं तत्र विकल्पः दातव्यः पदान्ते कथंचित् संहिता एव विकल्पेन भवति संहितायाः अभावे एकं रूपं भवति so please understand when you have something like say griham gacchami okay अत्र संहिता नास्ति चेत् संहितायाः अभावे क्षम्यतां संहितायाः अभावे गृहं पॉज गच्छामि इति वक्तुं शक्यते which is not preferred but okay it is possible किन्तु यदा संहिता अस्ति चेत् तत्र अनुस्वारसन्धिः नित्यः अस्ति अतः अनुस्वारः निश्चयेन करणीयः तत्र मकारस्य उपयोगः कर्तुं नैव शक्यते गृहं गच्छामि इति अनुस्वारः कर्तुं शक्यते अनुस्वारे कृते परसवर्णः विकल्पेन भवति अतः परसवर्णः विकल्पेन कर्तुं शक्यते तर्हि संहितायाः सत्त्वे अनुस्वारः परसवर्णः इति रूपद्वयं साधु संहिता नास्ति चेत् मकारसहितं रूपं साधु there is a clear very clear difference between संहितायाः अभाव and संहितायाः सत्त्वे सन्धेः विकल्पः you should never ask a question on why there is a sandhi vikalpa when samhita itself is vikalpa it is a clear difference in many cases okay. संहिता नास्ति चेत् सन्धिः नैव भवति इत्यर्थः संहिता अस्ति चेत् सन्धिः भवति तत्र कदाचित् विकल्पः भवति okay. अस्तु So there are a couple of questions about the project. So first thing about the selection of texts. If you have not selected the text so far, so please go to the sheet. There is a sheet called texts. Okay. Atra pashyanti chet. So you have something, there is a work allotment sheet and there is a template list of sandhis and texts. So there are some in blue. Right, so tatra kim asti, there are some texts in which some portions are still available. So if you have still not selected the text, please try to see if you can take one of these blue marked texts so that we can complete those texts. Yatra yatra neela varnena chinhitam asti, tatra you have some available stuff if you need ideas. Whatever is in white has already been fully taken. So please don't take up those texts. Okay. So atra work allotment madhye tatra details sthapayitum shakyate. Kutrapi sandehah asti chet kripaya email preshayantu. If you have done some samples, you want to get it reviewed. So there are a few people who are helping me to review the samples. So please send it by email to my email ID. I will forward it to the volunteers and they will help you with guiding you with any changes that are to be made. So please feel free to send in your samples. So should we enter in Google Sheet or in Excel spreadsheet? You should not enter in this particular file. You can download this as Excel and you can work in Excel, or you can make a copy as a Google Sheet and do a separate Google Sheet of your own. Once you are done, you have to upload it to Google Drive. Whatever file you have, whether you have an Excel or a spreadsheet or whatever, you can just put it to the drive which is given in the template. Okay. Please don't add any sheets here or put any data into this particular file. You have to just send your file as separately. Should we do samasta padas? Yes.
you have to split the samasta padas, and if there is a sandhi, and mention it. Don't do any sandhi between prakriti and pratyaya. Okay, say for example Rama and there is a sandhi, but you don't need to go into any such sandhis. Only separate words, or say dhatu upasarga, or within a samasta pada you can split. Okay, I think that's it for today. We will stop and we will meet in the next class. येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। So there is a question, a couple more questions. Yes, Sudha Bhagini. Mahoday, in this one of the slides, it was written Avayavaha in the Agama slide. What is the meaning? Yeah, Avayava is a part of it. So it will be yes. added to the dhatu and it becomes a part of the dhatu. So if you are adding a agama to the dhatu, it is as good as a part of the dhatu. Okay, Antavayavaha. That we will go into details in later classes. For now, you don't need to worry about it. That's it. So it literally means that if you are making adding akara to bhu, so abhu is a dhatu. So it becomes a part of the dhatu. If you are adding idagama to a pratyaya, the agama doesn't stand alone. It doesn't stand as a disjoint one. It will become a part of the pratyaya. So if you are adding idagama to a pratyaya, the e plus pratyaya is whole considered the pratyaya. And in that slide for the tit and the kit also, when you showed the tit first, no ma'am, the next one, the pictorial depiction, the chart. The next slide, 17 slide. Yeah, 17 slide. Yeah. Here, the E was going to the after the dhatu. The word after the dhatu. No. It was going to the beginning of the pratyaya. Dve ityasya idagamaha. Okay. It is going to the pratyaya only. That is why it is clearly id is the dhatu and idve is the pratyaya. If you are adding the idagama to the pratyaya, it becomes a part of the pratyaya. But in bhish, if you are adding the agama to the dhatu, it becomes a part of the dhatu. It doesn't go to the pratyaya. It looks like you are adding it in the middle, but it is never in the middle. It is either to the end of the dhatu or to the beginning of the pratyaya, and there is a significant difference in that. Okay, ma'am. Dhanyawad. We will get that. All those are, we don't need to worry about right now, but the distinction is there. That is why the sutra clearly says it becomes a beginning part or the ending part of the sthani. So the sthanis are different in both the cases. In slide 17, the sthani was different, and slide 18, the sthani was different. Yes. Dhanyawad. Yeah. Okay, there is a question. There were some exercises in the end of chapter 6. So as usual, we will upload the answers. So they will not be discussed in the class, but we will upload the answers by next week and you can check it with that. Okay. So there is a question, what are the signs in Kupvoh Kahpaucha? It is just the Jihva Muliya and Upadmaniya. So Ka is Jihva Muliya and Upa is Padmaniya.